गोविन्दाभ्यां नमः स्वाहा। श्री राधाकृष्णाभ्यां नमः स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं वायुर्मारुण्यो मृत्योर्मुक्षीमा स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं वायुर्मारुण्यो मृत्योर्मुक्षीमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं वायुर्मारुण्यो मृत्योर्मुक्षीमामृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं वायुर्मारुण्यो मृत्योर्मुक्षीमामृतात् स्वाहा। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुखान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः स्वाहा। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयभ्यस्त्राहिनो देवी दुर्गा देवी नमोऽस्तुते स्वाहा। लोकान् त्वहं सतुष्टा रुष्टा कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्दराणां त्वामाश्रिता ह्याश्रयिता प्रयान्ति स्वाहा। जयन्ती काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोऽस्तुते स्वाहा। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तुते स्वाहा। काली काली महाकाली कालिके परमेश्वरी सर्वानन्दकरे देवी नारायणी।